प्रिय प्रेक्षकाः, अत्र कल्याणवर्मणः सारावल्यां द्विग्रह-तिग्रहयोगानां चर्चा वयं कृतवन्तः आस्मः। अत्र चतुर्ग्रहयोगानां चर्चामेव वयमत्र कुर्मः। अत्र चतुर्ग्रहयोगग्रहाः के इति वयं चर्चां कुर्मः। अत्र चतुर्ग्रहाः आदित्यः, चन्द्रः, कुजः, बुधश्च। येषां ग्रहाणां योगे जातः नरः कीदृशः भवति इति कल्याणवर्मा अत्र विशदीकरोति। लिपिकर-तस्कर-मुखरो रोगी मायाप्रपञ्चकुशलश्च बुधरविभौमशशाङ्कैः एकस्थैः पुरुषो भवति। अतः योगेऽस्मिन् जातः नरः कः भवति? सः लिपिकरः भवति। लिपिं करोति इति लिपिकरः। सः लिपिलेखनवृत्त्या एव स्वस्य जीवितं नयति। लिपिकर्मणः इत्यस्य अत्र केन्द्रग्रहेषु बुधः अस्ति। प्रिण्टिङ्ग् टेक्नालजि लिपिसाङ्केतिकविद्यायां कुशलः ग्रहः भवति बुधः। सूर्यश्च चन्द्रश्च योगे च यन्त्र अश्मकारिणं नरं जनयति इति दिग्ग्रहयोगे वराहमिहिर आचार्यश्च सूचितवान् खलु। अतः यान्त्रिकमेखलायां प्रिण्टिङ्ग् टेक्नालजि मेखलायाम् अथवा लेखनविषये अस्य अङ्गीकारः लभते, सः सम्यक् रीत्या अस्मिन् विषये प्रशोभते च। पुनः सः जनः तस्करः भवति। तस्करः इत्यस्य सः चोरः भवति। सः चौर्यवृत्तिं सः व्यावृतः भविष्यति। पुनश्च सः मुखरः भवति। मुखरः इत्यस्य शब्दायमानः भवति इत्यर्थः। सः सदसि शब्दायमानः एव वर्तते इत्यर्थः। पुनश्च सः मनुष्यः रोगी भवति। रोगः अस्य अस्ति इति रोगी। सः रोगेन आतुरः भवति, रोगातुरः भवति इत्यर्थः। पुनश्च सः नरः मायाप्रपञ्चकुशलः भवति। मायाप्रपञ्चे सः कुशलः भवति। सः इन्द्रजालादि मायाविषयेषु सः निष्णातः भवति। इन्द्रजालात् मायां कृत्वा अस्मिन् समाजे बहवः मायावादिनः सन्ति। तेषु मायाविषयेषु सः निष्णातः भवति इत्यर्थः। अतः एव चतुर्ग्रहाणां योगनिरूपणं कल्याणवर्मणा ईदृशरीत्या कृतमस्ति। धन्यवादः।